वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नमः सर्वेभ्यः मित्राणि भवतां समेषां हार्दं हार्दं स्वागतम्। अधुना अहं सम्प्रदानकारकस्य प्रश्नोत्तरीं प्रस्तौमि। अत्र केचन प्रमुखाः प्रश्नाः सन्ति। एसएसबी परीक्षायाः कृते इमे प्रश्नाः उपयोगिनः वर्तन्ते। पुनः अन्येषामपि परीक्षार्थिनां कृते उपयोगाय कल्पते, यथा टीजीटी पीजीटी पुनः नेट पीएचडी एंट्रांस निमन्ते अपि एषा प्रश्नोत्तरी उपकारिणी भविष्यति। तत्र वैयाकरणसिद्धान्तकौमुद्याः आधारेण प्रश्नाः निर्मिताः वर्तन्ते। प्रौढग्रन्थानाम् आधारेण अपि केचन प्रश्नाः वर्तन्ते, यथा वाक्यपदीयं, भूषणसारः। एतेषां ग्रन्थानाम् आधारेण अपि केचन प्रश्नाः अत्र वर्तन्ते। अतः किञ्चित् भवन्तः प्रत्येकं प्रश्नमपि ससावधानं पश्यन्तु, यथा भवन्तः अपि परीक्षायाम् उत्तीर्णतां प्राप्स्यन्ति। चलतु आरभामहे। अत्र 30 प्रश्नाः वर्तन्ते। 30 प्रश्नानाम् अवलोकनेन भवतां सिद्धता अपि त्वरान्विता भविष्यति इति अहं चिन्तयामि, भवताम् उपयोगाय कल्पते। अस्तु, तर्हि तत्र प्रथमः प्रश्नः अस्ति, कर्मणा यम् अभिप्रैति सः। तर्हि अत्र विकल्पाः सन्ति, कर्म, करणं, सम्प्रदानम्, अपादानं। तर्हि एतस्य सम्यक् उत्तरं भवति सम्प्रदानं। कर्मणा यम् अभिप्रैति सः सम्प्रदानं भवति। हाउ मेनी टाइप्स ऑफ सम्प्रदान? पश्यतु, एतादृशः प्रश्नः आगच्छति ओडिसायां परीक्षायां। तर्हि तत्र सम्प्रदानस्य कति भेदाः वर्तन्ते, कति प्रकाराः सन्ति। तर्हि तत्र सम्प्रदानं त्रिधा विभज्यते। तर्हि 3 प्रकाराः सन्ति। अग्रेपि ज्ञातुं शक्यते के तत्र विभागाः, के प्रकाराः वर्तन्ते। दिस् इज नॉट ए डिविजन ऑफ सम्प्रदान। सम्प्रदानस्य एषः प्रकारः नास्ति इति पृच्छति। पश्यतु, सम्प्रदानस्य भेदत्रयम् अस्ति। एकं भवति अनिराकर्तृकं, द्वितीयं भवति आनुमन्त्रिकं, तृतीयं भवति प्रेरकं। परन्तु प्रतिकारकम् इति सम्प्रदानस्य भेदः न वर्तते। तर्हि एतस्य सम्यक् उत्तरं भवति प्रतिकारकम्। तदनन्तरं प्रश्नः अस्ति, उपाध्यायाय गां ददाति। अत्र सम्प्रदानं कीदृशम् अस्ति? उपाध्यायाय गां ददाति, हियर द सम्प्रदानम् इज। तर्हि उपाध्यायाय गां ददाति इति उदाहरणं कस्य सम्प्रदानस्य अस्ति? अत्र आनुमन्त्रिकं वर्तते। तर्हि एतस्य उत्तरं भवति आनुमन्त्रिकं सम्प्रदानम्। अभिहिते सम्प्रदाने का विभक्तिः भवति? अभिहिते नाम प्रधाने। यदा सम्प्रदानं प्रधानं भवति तदानीं सम्प्रदाने का विभक्तिः भवति? तर्हि अभिहिते सम्प्रदाने तत्र प्रथमा विभक्ति भवति, प्रातिपदिकार्थमात्रे प्रथमा भवति अभिहिते सम्प्रदाने। पत्येशेते, अत्र कर्ता अभिप्रैति केन? तर्हि प्रश्नः अस्ति, पत्येशेते, अत्र कर्ता अभिप्रैति केन अभिप्रैति? कर्मणा, क्रियया, करणेन, अपादानेन। तर्हि एतस्य पश्यतु सम्यक् उत्तरं किं भविष्यति? तत्र शेते इति क्रिया अस्ति। तर्हि क्रियया यम् अभिप्रैति स सम्प्रदानमिति तत्र वार्तिकमपि अस्ति। तर्हि क्रियाद्वारा एव अभिप्रैति। तर्हि अत्र क्रियया इति उत्तरं सम्यक् भवति। यजेः कर्मणः का संज्ञा भवति? तत्र यजेः कर्मणः, यज धातोः प्रयोगे कर्मणः नाम कर्म यत् पदम् अस्ति तस्य का संज्ञा भवति? तर्हि यजेः कर्मणः करणसंज्ञा। तर्हि करणसंज्ञा भवति। सूर्याय अर्घ्यं ददाति, हियर द सम्प्रदानम् इज सूर्याय अर्घ्यं ददाति। अत्र कीदृशं सम्प्रदानम् अस्ति? पश्यतु, सूर्याय यदा अर्घ्यं दीयते तदानीं किं सः अनुमतिं दातुं शक्नोति वा? न शक्नोति। अतः अत्र निराकरणमपि कर्तुं न शक्नोति। तर्हि सूर्याय अर्घ्यं ददाति इत्यत्र सम्प्रदानं भवति अनिराकर्तृकं सम्प्रदानम्। सम्प्रदानसंज्ञां न विदधाति। सम्प्रदानसंज्ञां न विदधाति, सम्प्रदानसंज्ञायाः विधानं न करोति। किं सूत्रं?
पश्यतु रुच्यर्थानां प्रीयमाणः इति सम्प्रदानसंज्ञा विदधाति, स्पृहेरीप्सितः विदधाति, अनुप्रतिगृणश्च अपि सम्प्रदानसंज्ञा विदधाति। परन्तु क्रुधद्रुहरूपसृष्टयोः कर्म इति कर्मसंज्ञाविधानं करोति तर्हि एतस्य उत्तरं सम्यक् भवति। गोपी स्मरात् कृष्णाय सपते अत्र सम्प्रदानसंज्ञां विदधाति, साक्षात् धातुः द्रष्टव्यः। तर्हि तत्र एकं सूत्रमस्ति, श्लाघनु स्थासपां गिंश्यमानः। तर्हि शप धातुः अस्ति, तर्हि शपते इत्यत्र श्लाघते, हनूते, तिष्ठते, तर्हि एतादृशप्रयोगः यदि भवति तर्हि अनेन सूत्रेण सम्प्रदानसंज्ञा विधीयते। तदनु विप्राय गां ददाति, हियर द सम्प्रदानम् इज, अत्र कीदृशं सम्प्रदानं वर्तते। विप्राय, आदौ विप्रः किं करोति, याचनां करोति, तर्हि नाम अत्र विप्रः कर्तारं प्रेरयति, मह्यं गां देहि इति। तर्हि अत्र प्रेरकं सम्प्रदानम् अस्ति, विप्राय गां ददाति इत्यत्र प्रेरकं सम्प्रदानं वर्तते। हरिः भक्ताय मोक्षं धारयति, अत्र सम्प्रदानसंज्ञां विदधाति, हरिः भक्ताय मोक्षं धारयति, अत्र धारयति प्रयोगः अस्ति, तर्हि धारेरुतमन्नः इति झटिति एव ज्ञातुं शक्यते। धारेरुतमन्नः सम्प्रदानसंज्ञां विदधाति। तदनन्तरं यजेः सम्प्रदानस्य का संज्ञा भवति, सम्प्रदानस्य यज धातोः प्रयोगे, पश्यतु यजेः कर्मणः करणसंज्ञा, परन्तु यज धातोः सम्प्रदानस्य का संज्ञा भवति, कर्मसंज्ञा। अनभिहिते संप्रदाने का विभक्ति भवति, अनभिहिते संप्रदाने, अनभिहिते नाम अनुक्ते, यथा अनुक्ते कर्मणि द्वितीया तथैव अनभिहिते संप्रदाने, अनुक्ते संप्रदाने का विभक्ति भवति, अनुक्ते संप्रदाने चतुर्थी विभक्ति भवति। पुष्पेभ्यः स्पृहयति, अत्र संप्रदानसंज्ञां विदधाति, अत्र स्पृह धातोः प्रयोगः। पश्यतु धातुः यदि ज्ञातः तत्र धातुना सह किं सूत्रं सम्बद्धं वर्तते यदि ज्ञातं तर्हि परीक्षायां सौकर्यं भवति उत्तरप्रदाने। तर्हि अत्र पुष्पेभ्यः स्पृहयति तत्र स्पृह धातुः अस्ति, तर्हि स्पृह धातोः कृते निर्मितमस्ति सूत्रं पाणिनिना स्पृहेरीप्सितः। परन्तु स्पृह धातु प्रयोगे यदि इप्सिततम भवति तर्हि तत्र द्वितीया, यथा पुष्पाणि स्पृहयति, तर्हि पुष्पाणि स्पृहयति चेत् तत्र पुष्पाणि अत्र इप्सिततमं कारकम् अस्ति, द्वितीया भवति। परन्तु केवलम् इप्सितः यदि भवति तर्हि तत्र चतुर्थी सम्प्रदानसंज्ञा भवति, तदनन्तरं चतुर्थी विधीयते। हरये रोचते भक्तिः, रुच धातुः अस्ति, अत्र सम्प्रदानसंज्ञां विदधाति, किं सूत्रं, तर्हि रुच्यर्थानां प्रीयमाणः। क्रोधद्रोहेर्षासूयार्थानां यं प्रतीकोपः, अत्र एवम् अस्ति, क्रोधद्रोह ईर्षासूयार्थानां यं प्रतीकोपः सः किं संज्ञकः, टाइपिंग मिस्टेक। तर्हि क्रोधद्रोह ईर्षासूयार्थानां यं प्रतीकोपः सः किं संज्ञकः भवति, सम्प्रदानसंज्ञकः भवति, यं प्रतीकोपः। तदनन्तरं तत्र चतुर्थी विभक्ति विधीयते। परिक्रयणे सम्प्रदानमन्यतरस्याम् इत्यत्र सम्प्रदानसंज्ञा कस्मिन् विकल्पेन भवति, तर्हि अत्र तत्र साधकतमकारके एव सम्प्रदानसंज्ञा भवति। यथा शतेन परिक्रीतः शताय परिक्रीतः, तर्हि शतं तत्र साधकतमकारकं, तर्हि साधकतमकारकस्य का संज्ञा भवति, करणसंज्ञा भवति, तर्हि करणे एव सम्प्रदानम् अन्यतरस्यां भवति। गुणेषु दोषाविष्करणं किं वर्तते, पश्यतु एतेषाम् अर्थः अवश्यं ज्ञातव्यः सर्वैः। तत्र क्रोधः नाम अमर्षः, द्रोहः अपकारः, ईर्ष्या अक्षमा, गुणेषु दोषाविष्करणं वर्तते असूया, तर्हि असूया वर्तते गुणेषु दोषाविष्करणं। वाताय कपिला विद्युत्, अत्र चतुर्थी विधानं करोति, तत्र वाताय कपिला विद्युत्, कपिला विद्युत् वर्तते उत्पातः, तत्र भूतविकारः, आकस्मिक भूतविकारः, अशुभसूचकः भूतविकारः भवति उत्पात। तेन यदि ज्ञापितः विषयः भवति तर्हि ज्ञापिते एव चतुर्थी विभक्ति भवति। तर्हि अत्र उत्पातेन ज्ञापिते च इति सूत्रेण वस्तुतः अत्र वार्तिकम् अस्ति, उत्पातेन ज्ञापिते च, अनेन एव चतुर्थी विधानं क्रियते। राजा क्रूरम् अभिक्रुध्यति, अत्र कर्मसंज्ञां विदधाति, राजा क्रूरम् अभिक्रुध्यति। एकक्षणम्,
तर्हि राजा क्रूरम् अभिक्रुध्यति यदा उच्यते तत्र क्रुधधातोः पूर्वम् अभि उपसर्गः अस्ति। अत्र कर्मसंज्ञाविधानं केन सूत्रेण क्रियते? तर्हि कर्मसंज्ञां विदधाति अत्र क्रुधद्रुहोरुपसृष्टयोः कर्म इति। तर्हि एतदेव सम्यक् उत्तरं भवति। ब्राह्मणाय हितम् अत्र चतुर्थी विधानं करोति। हितशब्दस्य योगे एव चतुर्थी भवति। तर्हि हितयोगे च वार्तिकं तत्र चतुर्थी विधानं करोति। भक्तिः ज्ञानाय कल्पते अत्र चतुर्थी विधानं करोति। पश्यतु कल्पते इति अस्ति क्लृपि सम्पद्यमाने च। तर्हि एतस्य उत्तरं भवति क्लृपि सम्पद्यमाने च। सम्प्रदानसंज्ञां विदधाति सम्प्रदानसंज्ञाविधानं करोति। एतेषु सम्प्रदानसंज्ञा पश्यतु अत्र क्लृपि सम्पद्यमाने च चतुर्थी विधानं करोति। क्रियार्थोपपदस्य च कर्मणि स्थानिनः अपि चतुर्थी विधानं करोति। तुमर्थाच्च भाववचनमपि भाववचनात् इति सूत्रमपि चतुर्थी विधानं करोति। परन्तु सम्प्रदानसंज्ञाविधायकं सूत्रम् अत्र अस्ति स्पृहेरीप्सितः। फलेभ्यः याति अत्र चतुर्थी विधानं करोति। फलेभ्यः याति इत्यत्र चतुर्थी विधायकं सूत्रमस्ति क्रियार्थोपपदस्य च कर्मणि स्थानिनः। तत्र फलानि आहर्तुं याति क्रियार्थोपपदमस्ति तुमुनन्तपद तस्य अप्रयोगे यदि प्रयोगः न भवति तर्हि तुमुनन्तस्य अप्रयोगे कर्मणि चतुर्थी भवति। तर्हि क्रियार्थोपपदस्य च कर्मणि स्थानिनः इत्यत्र फलेभ्यः याति उदाहरणं दत्तं। विप्रायगां प्रतिशृणोति पश्यतु प्रति पुनः श्रु अस्ति तर्हि प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता अनेनैव सम्प्रदानसंज्ञा विधीयते। कारकं बहु सरलं भवति। किञ्चित् भवन्तः यदि ससावधानं पठन्ति प्रश्नस्य दर्शनेनैव उत्तरं ज्ञातुं शक्यते। गत्यर्थकर्मणि चेष्टायाम् अनध्वनि के भवतः। गत्यर्थकधातोः कर्मणि यदि चेष्टा वर्तते अनध्वनि कर्मणि तत्र विभक्तिद्वयं भवति। तर्हि अत्र के भवतः इति उच्यते द्वितीया पञ्चम्यौ चतुर्थी न तृतीया चतुर्थ्यौ द्वितीया चतुर्थ्यौ पञ्चमी चतुर्थ्यौ। तर्हि एतस्य उत्तरं भवति द्वितीया चतुर्थ्यौ। ग्रामं गच्छति ग्रामाय वा गच्छति इति साधु। यागाय याति अत्र चतुर्थी विधानं करोति। यागाय याति अत्र चतुर्थी विधायकं किं वर्तते वार्तिकम् अथवा सूत्रं। तर्हि यागः इति अस्ति भाववाचकं पदं। तर्हि यज् धातोः यदा घञ् प्रत्ययः विहितः तर्हि तत्र तुमर्थाच्च भाववचनात् अथवा यष्टुं याति इति अर्थे वयं यागाय याति वक्तुं शक्नुमः। तदनन्तरमस्ति मुक्तये हरिं भजति। मुक्तये हरिं भजति अत्र चतुर्थी विधानं करोति। तर्हि अत्र चतुर्थी विधायकं किम् अस्ति मुक्तये हरिं भजति इत्यत्र तादर्थे चतुर्थी वाच्या। तदनन्तरमस्ति कृष्णाय राध्यति। कृष्णाय राध्यति इत्यत्र राधधातुः अस्ति। तर्हि राध्यति इति चेत् अत्र ज्ञातुं शक्यते राधिक्ष्योर्यस्य विप्रश्नः। तर्हि एतस्य उत्तरं भवति सम्प्रदानसंज्ञाविधायकं वर्तते राधिक्ष्योर्यस्य विप्रश्नः। तर्हि एवं प्रकारेण उदाहरणेन सह सूत्रम् अस्माभिः ज्ञातव्यमस्ति। किम् उदाहरणं कस्य सूत्रस्य कस्य वार्तिकस्य वा केन नियमेन तत्र सम्प्रदानसंज्ञा विहिता सम्प्रदानस्य के प्रकाराः सन्ति पुनः उदाहरणं दीयते चेत् कथं ज्ञातुं शक्यते सम्प्रदानं किम् अस्ति इति भवन्तः किञ्चित् अवश्यम् अवलोकयन्तु। यदि आवश्यकं तर्हि एतत् कृपया पुस्तिकायां लिखन्तु। प्रमुखाः प्रश्नाः वर्तन्ते परीक्षायाः कृते अवश्यम् उपयोगाय कल्पते। भवन्तः यदि इच्छन्ति तर्हि एतत् अन्येभ्यः परीक्षार्थिभ्यः अपि प्रेषयन्तु। तर्हि सर्वेषां कृते धन्यवादाः। पुनर्मिलामः। जयतु भारतं जयतु संस्कृतं। शुभं भूयात्। आगामिन्याः परीक्षायाः कृते नैकानि अभिनन्दनानि मदीयाः शुभकामनाः वर्तन्ते।